ఓం ఆదిత్యాయ నమ శ్రీ ఆదిత్య ద్వాదశనామ స్తోత్రం ఈ స్తోత్రాన్ని సాధారణంగా ప్రాతకాలంలో సూర్యోదయ సమయంలో పఠించటం అత్యంత శ్రేయస్కరం ఆదిత్య ద్వాదశనామ స్తోత్రం అనేది భగవానుడికి సంబంధించిన పన్నెండు నామాలని స్థుతించే ఒక శక్తివంతమైన స్తోత్రం ఈ స్తోత్ర పారాయణం వలన సమస్త దుఃఖ నివారణ ఆరోగ్యము దీర్ఘాయుష్యు దారిద్ర్య నిర్మూలన కోరికల సిద్ధి దుస్వప్న నాశనము కలుగుతుందని ఫలశ్రుతి ఆదిత్య ప్రథమం నామం ద్వితీయం తు దివాకర తృతీయం భాస్కర ప్రోక్ చతుర్థం ప్రభాకర పంచమంతు సహస్రాంశు షష్టం చైవోచన సప్తమం హరిదశ్వ అష్టమంతు విభావసుః नवमं दिनकृतु प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थदारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमन्तुसहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमन्तुसहस्रांशुः षष्टं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमन्तु विभावसुः नवमं दिनक्रुतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं विभावसुः नवमं दिनकृतु प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयी मूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत्प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्टं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रुतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत्प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थदारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतु प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयी मूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थदारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमन्तुसहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुद्धाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्टं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत्प्रातरुद्धाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थदारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतु प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्टहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थदारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु पञ्चमन्तुसहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनक्रतुप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुद्धाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्थारोग्यं लभते मोक्षमेव च इति आदित्यद्वादशनामस्तोत्रं सम्पूर्णम्